प्रणम्यं शिरसादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यं आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशीं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यः पठेन्नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मास्यै फलः लभेत् संवत्सरेण सिद्धिस्य लभते नात्र संचयः अष्टभ्यो ब्रह्मणेभ्यस्य लिखित्वा समर्पयेत् तस्य विद्य भवेत् सर्वगणेशस्य प्रसादतः इति श्री नारदपुराणे संकटनाशन गणेश स्तोत्रं सम्पूर्णम्।